सर्वेभ्यः नमस्कारः। सर्वेभ्यः विश्व संस्कृत दिनस्य संस्कृत सप्ताहस्य च हार्दाः शुभकामनाः। संस्कृत भाषा ज्ञानभाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन वयं संस्कृतेन सम्भाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यम्। मेधाशक्तिः स्मरणशक्तिः च संस्कृतेन वर्धते। अतः सर्वे अपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति निवेदनम्। अधुना तु पठनार्थं बहवः उपायाः सन्ति। तेषाम् उपयोगं कुर्मः चेत् महान् लाभः भविष्यति। वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं विश्वपोषकम्। धन्यवादाः। धन्यवादाः।